विवस्वानारो वानुत्तरां दिवं देवः हृद्रोगं मम सूर्यो हरिमाणं चासु नाशयतु निमिषार्धेनैकेन द्वे चशते द्वे सहस्रे द्वे क्रममाणयोजनानाम् नमोऽस्तु ते नलिननाधाय कर्मज्ञानकदशकं मनश्च जीवयति विश्वसर्गाय द्वादशधायो विचरति च द्वादशमूर्तिरस्तु मोदया त्वं हि यजोरुप्सामः त्वमागमस्त्वं वषत्कारः त्वं विश्वं त्वं हंसः त्वं भारो परमहंसश्च शिवरूपाज्ञानमहं त्वत्तो मुक्तिं जनार्दनकारात् शिखिरूपादैश्वर्यं त्वत्त चारोग्यमिश्चामि त्वचिदोषादृशिदोषाः हृदि दोषायेऽखिलेन्द्रिययज दोषाः तां पूषाः तदोषः ता किञ्चिद्रोषाग्निना दहतु धर्मार्दकाममोक्षप्रतिन्दानुग्रतापवेगकरान् बन्दीकृतेन्द्रियगणान् गदान् विखण्डयतु चण्डां सुहू <laughs> येन विनेदौ तिमिरौ जगदे चरमचरमखिलौ द्रुतबोधं तनलिनी भर्तारं हर्तारमापदामीडे हर्तारमापदामीडे यस्य सहस्राभीषोरभिषु लेशो हिमां भासयति नक्तमखिलम् भेदयतु विपद्गणा न रुणः तिमिरमिव नेत्र तिमिरं पटलमिवा शेषरोगपटलौ नः काशमिवाधिनिकायं कालपितारोगयुक्ततां हरतात् स्मरी गदार्शस्त्वद्दोषमहोदरप्रमेहां च ग्रहणीभगन्धराख्या महति त्वं मेरुजोहंसी त्वं माता त्वं शरणं त्वं धाता त्वं धनं त्वं माचार्यः त्वं त्राता त्वं हर्ता विपदामर्कप्रसीद मम भानो साम्बस्य पुरो पठतां भाग्यसमृद्धिः समस्तरोगक्षयस्य स्यात् उद्यन्नद्य विवस्वानारो वानुत्तरां दिवं देवः हृद्रोगं मम सूर्यो चासु नाशयतु निमिषाध्येनैकेन द्वे चशते द्वे सहस्रे द्वे क्रममाणयोजनानां नमोऽस्तु तेन लीननाथाय कर्मज्ञानकदशकौ मनश्च जीवयति विश्वसर्गाय द्वादशधायो विचरति च द्वादशमूर्तिरस्तु मोदया <laughs> त्वं हि यजौ यजोरुप्सामः त्वमागमस्त्वं वषत्कारः त्वं विश्वं त्वं, त्वं हंसः त्वं भारो परमहंसश्च शिवरूपा ज्ञानमहं त्वत्तो मुक्तिं जनार्दनकारात् शिखिरूपादैश्वर्यं त्वत्तश्चारोग्यमिश्चामि त्वचिदोषादृशिदोषाः हृदि दोषायेऽखिलेन्द्रिययजदोषाः तान् पूषाः तदोषः किञ्चिद् दहतु धर्मार्दकाममोक्षप्रतिन्दानुग्रतापवेगकरान् बन्दीकृतेन्द्रियगणान् गदान् विखण्डयतु येन विनेदौ तिमिरौ जगदे चरम चरमचरमखिलं द्रुतबोधं तनलिनी भर्तारं हर्तारमापदामीडे हर्तारमापदामीडे यस्य सहस्राभीषोरभिषु हिमां भासयति नक्तमखिलं भेदयतु विपद्गणा नरुणः तिमिरमिव नेत्रतिमिरं पटलमिवा शेषरोगपटलौ नः काशमिवाधिनिकायम् रोगयुक्ततां हरतात् वातास्मरी गदार्शस्त्वग्दोषमहोदरप्रमेहां च ग्रहणीभगन्धराख्या महती मे त्वं माता त्वं शरणं त्वं धाता त्वं धनं त्वं माचार्यः त्वं त्राता त्वं हर्ता विपदामर्कप्रसीद मम भान्याद्वादशकं साम्बस्य पुरो नभस्तलात् पठतां भाग्यसमृद्धिः समस्तरोगक्षयस्य उद्यन्नद्य विवस्वानारो वानुत्तरां दिवं देवः हृद्रोगं मम सूर्यो हरिमाणं चासु नाशयतु निमिषार्धेनैकेन द्वे चशते द्वे सहस्रे द्वे क्रममाणयोजनानां नमोऽस्तु तेनलिननाधाय कर्मज्ञानकदशकं मनश्च जीवयति विश्वसर्गाय द्वादशधायो विचरति च द्वादशमूर्तिरस्तु मोदया त्वं हि यजोरुप्सामः त्वमागमस्त्वं वषत्कारः त्वं विश्वं त्वं, त्वं हंसः त्वं भारो परमहंसश्च शिवरूपा ज्ञानमहं त्वत्तो मुक्तिं जनार्दनकारात् शिखिरूपादैश्वर्यं त्वत्तश्चारोग्यमिश्चामि त्वचिदोषादृशिदोषाः हृदि दोषायेखिलेन्द्रिययज दोषाः पूषाः तदोषः किञ्चिद् द्रोषाग्निना दहतु धर्मार्दकाममोक्षप्रतिन्दानुग्रतापवेगकरान् बन्दीकृतेन्द्रियगणान् गदान् विखण्डयतु चण्डां येन विनेदौ तिमिरौ जगदे चग्रसति चरमचरमखिलं द्रुतबोधं तनलिनी भर्तार हर्तारमापदामीडे हर्तारमापदामीडे यस्य सहस्राभीषोरभिषु हिमांसुबिम्बगतः सुबिम्बगतः भासयति नक्तमखिलं भेदयतु विपद्गणा नरुणः तिमिरमिव नेत्र तिमिरं पटलमिवा नः काशमिवाधिनिकायम् रोगयुक्ततां हरतात् वातास्मरी गदार्शस्त्वग्दोषमहोदरप्रमेहां च ग्रहणी भगन्धराख्या महति त्वं मे त्वं माता त्वं शरणं त्वं दाता त्वं धनं त्वं माचार्यः त्वं त्राता त्वं हर्ता विपदा विपदामर्कप्रसीद मम भानु <laughs> इत्यार्याद्वादशकं साम्बस्य पुरो नभस्तलात् पठतां भाग्यसमृद्धिः समस्तरोगक्षयस्य स्यात् उद्यन्नद्यवस्वानारो वानुत्तरां दिवं देवः हृद्रोगं मम सूर्यो हरिमाणं नाशयतु निमिषार्धेनैकेन द्वे चशते द्वे सहस्रे द्वे क्रममाणयोजनानां नमोऽस्तु तेन लिननाधाय कर्मज्ञानकदशकं मनश्च जीवयति विश्वसर्गाय द्वादशधायो विचरति च द्वादशमूर्तिरस्तु मोदया <laughs> त्वं हि यजौ यजोरुप्सामः त्वमागमस्त्वं वषत्कारः त्वं विश्वं त्वं, त्वं हंसः त्वं भारो परमहंसश्च शिवरूपा ज्ञानमहं त्वत्तो मुक्तिं जनार्दनकारात् शिखिरूपादैश्वर्यं त्वत्तश्चारोग्यमिश्चामि त्वचिदोषादृशिदोषाः हृदि दोषायेऽखिलेन्द्रिययजदोषाः तान् पूषाः तदोषः किञ्चिद् दहतु धर्मार्दकाममोक्षप्रतिन्दानुग्रतापवेगकरान् बन्दीकृतेन्द्रियगणान् गदान् विखण्डयतु येन विनेदौ तिमिरौ जगदे चग्रसति चरमचरमखिलं द्रुतबोधं तनलिनी भर्तारं हर्तारमापदामीडे हर्तारमापदामीडे यस्य सहस्राभीषोरभिषुलेशो हिमां सुबिम्बगता भासयति नक्तमखिलं भेदयतु विपद्गणा नरुणः तिमिरमिव नेत्रतिमिरं पटलमिवा शेषरोगपटलौ नः काशमिवाधिनिकायम् कालपितारोगयुक्ततां हरतात् वाता स्मरी गदार्शस्त्वग्दोषमहोदरप्रमेहां च ग्रहणी मे त्वं माता त्वं शरणं त्वं दाता त्वं धनं त्वं आचार्यः त्वं त्राता त्वं हर्ता विपदामर्कप्रसीद मम भान्याद्वादशकं साम्बस्य पुरोनभस्थलात् पतितं भाग्यसमृद्धिः समस्तरोगक्षयस्य उद्यन्नद्य विवस्वानारो वानुत्तरां दिवं देवः हृद्रोगं मम सूर्यो हरिमाणं नाशयतु निमिषार्ध्येनैकेन द्वे चशते द्वे सहस्रे द्वे क्रममाणयोजनानां नमोऽस्तु तेनलिननाथाय कर्मज्ञानकदशकं मनश्च जीवयति विश्वसर्गाय द्वादशधायो विचरति च द्वादशमूर्तिरस्तु मोदया त्वं हि यजौ यजौरुप्सामः त्वमागमस्त्वं वषत्कारः त्वं विश्वं त्वं हंसः त्वं भारो परमहंसश्च शिवरूपा ज्ञानमहं त्वत्तो मुक्तिं जनार्दनकारात् शिखिरूपादैश्वर्यं त्वत्तश्चारोग्यमिश्चामि त्वचिदोषादृशिदोषाः हृदि दोषायेऽखिलेन्द्रिययजदोषाः तान् पूषाः तदोषः किञ्चिद्द्रोषाग्निना दहतु धर्मार्दकाममोक्षप्रतिन्दानुग्रतापवेगकरान् बन्दीकृतेन्द्रियगणान् गदान् विखण्डयतु येन विनेदौ तिमिरौ जगदे चग्रसति चरमचरमखिलं द्रुतबोधं तनलिनी भर्तारं हर्तारमापदामीडे हर्तारमापदामीडे यस्य सहस्राभीषोरभिषुलेशो हिमां भासयति नक्तमखिलं भेदयतु विपद्गणा नरुणः तिमिरमिव नेत्रतिमिरं पटलमिवा शेषरोगपटलौ नः काशमिवाधिनिकायम् रोगयुक्ततां हरतात् वाता स्मरी गदार्शस्त्वग्दोषमहोदरप्रमेहां च ग्रहणी भगन्धराख्या मे त्वं माता त्वं शरणं त्वं दाता त्वं धनं त्वं माचार्यः त्वं त्राता त्वं हर्ता विपदामर्कप्रसीद मम भानु भान्याद्वादशकं <laughs> साम्बस्य पुरो न पतताम् भाग्यसमृद्धिः समस्तरोगक्षयस्य स्यात् इति श्री साम्बकृतद्वादचार्य सूर्यस्तुति सम्पूर्णम्